गणेशपुराणम् क्रीडाखण्ड पञ्चषष्टितमोऽध्यायः। बुद्धेर्विजयः। क उवाच श्रुत्वा बुद्धिवचो देवो हर्षं प्राप्य जगादताम्। देव उवाच गच्छ युध्यस्व दैत्येन जयितं यश आप्नुहि। एवमुक्त्वा सुवासांसि ददौ तस्यै विनायकः। सा च नत्वा तदा देवं ययौ दैत्यं रणं प्रति। तस्याक्ष्वेडितशब्देन कम्पितं भुवनत्रयम्। वदनानिर्ययौ तस्य एका शक्तिर्गरीयसी। जटिला विकृतास्या च जगद्भक्षणलालसा। विशालाभ्यां तु नेत्राभ्यां त्यजन्ते ज्वालसञ्चयान्। दहन्ति दैत्यसेनां सा ययौ सा च पपालः। दर्शने पतितदैत्यास्तस्य केचिद् गतासवः। अन्ये त्वतर्कयन् क्वाद्य गन्तव्यं क्व सुखं भवेत्। केचिदाहुर्धाव धाव देवान्तकमृता वयम्। एवं कोलाहलं श्रुत्वा ययौ देवान्तकः पुरः। सज्जं कृत्वा धनुशीघ्रं शराणाशिविषोपमान्। ससर्ज तस्य गात्रेषु दर्शयन् पाणिलाघवम्। आच्छाद्य भाणुं तन्मूर्ध्नां बाणजालैस्तथा विधैः। साप्रसार्य महद्वक्त्रं बिसवद्गिलतेशरान्। तूणीरास्तस्य दैत्यस्य सर्वे रिक्तास्तदाभवन्। न तस्यास्तृप्तिरभवत् राक्षसस्येव मानुषैः। देवान्तकं क्षीणशक्तिं दृष्ट्वा सा सैन्यमाययो। भक्षयामास तान् दैत्यान् कांश्चिद्धस्तादपातयत्। कांश्चित् गले विनिक्षिप्य चूर्णयामास चापरान्। असंख्यकोटिर्दैत्यानां भक्षिताश्चूर्णिता हताः। चूर्णयन्ति पदाघातैः कांश्चिद्देवान्तकं ययो। तमुवाच तदा सा तु विषमे भग गह्वरम्। यत्र ते शेरते दैत्या मातुर्गर्भं गता इव। ये भक्षिता मृतास्ते मे जठरे जीर्णतां गताः। तद्भित्या स पपालाशु मूत्रविड्गन्धविह्वलः। यत्र यत्र प्रलीनोऽभूत् तत्र तत्रापि सा यया। बभ्राम स्वर्गलोकान् स पातालानि दिशो दश। ततः शिखां समाक्रम्य धृत्वा तं प्राक्षिपद्भगे। तया सह ततो बुद्धिर्विनायकमुपायय। ननामतां पुरस्कृत्य मदघूर्णितलोचनां।
पातयन्ती मुभयतः स्तनाघाताद्वनस्पतीन् शरधाराश्च घनवत् स्रवन्ती मन्दगामिनी निराकरोत्करालां तां दृष्ट्वा देवो विनायकः निराकृतायां तस्यां तत् भगाद्दैत्योपतद्भुवि सोऽपि दुर्गन्धिरित्येव दूतैः सन्त्याजितो बहिः स तु संज्ञां समासाद्य स्नात्वा तूष्णीं गृहं यया व्रीडितोऽधो मुखश्चिन्तां यातो म्लानोऽसि दुःखितः बुद्ध्या निवेदिता सा तु ननाम तं विनायकम् तां दृष्ट्वा जहसुर्बिभ्योर्मम्लुः प्रेतुश्च केचन तथा सैनं जगादाशु भक्षिता दैत्यवाहिनी सोऽपि देवान्तकपायो निक्षिप्य स्थापितो भया इदानीं वसति स्थानं देहि देव दयानिधे देवोवाच वञ्चयित्वा गतो दैत्यो गृहं स्वं दैत्यनाशिनी तवापि पौरुषं ज्ञातं शक्रादेभ्योऽधिकं मया विषवक्त्रं ममैव त्वं विश्रान्तिं तत्र गच्छ च अहं तं साधयिष्यामि मा चिन्तां कर्तुमर्हसि कवच एवमाकर्ण्य तद्वाक्यं दृष्ट्वा वक्त्रं विवेशसा सुष्वाप परमप्रीता मातुरङ्के यथार्भकः उदरे देवदेवस्य सर्वलोकनिवासिनी उदरे देवदेवस्य सर्वलोकनिवासिनी इति श्रीगणेशपुराणे क्रीडाखण्डे बुद्धिविजयो नाम 65तमोऽध्यायः।